सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अस्मिन् पुनरावृत्तिवर्गे सर्वेषां स्वागतम्। एनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनेये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदी। अद्य सप्तमाध्यायस्य चतुर्थ पादस्य पारायणं कुर्मः। ये वक्तुम् इच्छन्ति अस्तमुनेन तु अष्टाध्याय विजयलक्ष्मी भगिनी वदति वा? आम भगिनी। सेवन फोर वन तह वा? आम। नौ चंग्युपधाया ह्रस्वः नांग्लोपिशा स्वृदिताम् भ्राजभास भाष दीप जीव न दृश्यते भगिनी। भ्राजभास भाष दीप जीव मील पीड़ा मन्य तरस्याम न दृश्यते वा? इदानीं दृश्यते। भ्राजभास भाष दीप जीव मील पीड़ाम अन्य तरस्याम लोपः पिबतेरिच्छाभ्यासस्य तिष्ठतेरित् जिघ्नतेर्वाः तेर्वा ऊर्त् नित्यं छन्दसि दयतेर्दिगीलिटि ऋतश्च संयोगादेर्गुणः ऋच्छत्युर्तां श्रुद्रुप्रां ह्रस्वो वा केनः न कपि आपोऽन्यतरस्यां रुद्रशोङि गुणः अस्य ते स्थुक् श्वयतेरः पतः पुं वच उं शीङः सार्वधातुके गुणः। अस्तु भगिनि, धन्यवादः। धन्यवादः। दीपा भगिनी, दीपा शंकर वदति वा? नमस्ते। नमस्ते भगिनी। एकविंशतितः मया अभ्यासः न कृतं, प्रयत्नं करोमि। शीङ् सार्वधातुके गुणः अयं ई ङेति उपसर्गाद् ध्रस्व ऊहतेः एतेर्लिङ्गि अकृत् सार्वधातुकयोर्दीर्घः च्वौ च ऋङ् ऋतः ऋङ् शयं लिङ्क्षु गुणोर्तिसंयोगाद्योः यङि च ई घ्राद्वोः अस्य च्वौ क्यचि च अशनायोदन्यधनाय बुभुक्षा पिपासा गद् गद् गद्धेर् गर्धेषु गर्धेषु न छन्दस्य पुत्रस्य दुरस्यु दुरस्यु द्रविणस्यु वृषण्यतिरिषण्यति अश्वाघस्यात् देवसुं नयोर् यजुषु काठके यजुषि काठके देवसुन्नयोर् यजुषि काठके कव्यध्वर पृतनस्यर्चि लोपः ध्यतिस्यति मास्थामित्तिकिति शाचोरन्यतरस्यां दधार्तेर्हिः
विभाषा चंदसी सुधित वसु वसुधि तनेम धितधिश्वधि शीयच दोदत घोहो अच उपसर्गात्तः अपोभि सह सहस्याधधातुके तासस्योर्लोपः रीच ह एति ईवर्णयोर्दीधिवेव्योः तनिमीमाघुरभलभशकपतपदामाच् आप्यप्युर्धामीत् दम्भ इच्च मुचो कर्मकस्य गुणो वा अत्र लोपोऽभ्यासस्य ह्रस्वः हलादिशेषः शर्पूर्वाखयः कुहो धन्यवादः सुंदरी माता 61 तः सुंदरी माता यू कैन टेल 61 तः शर्पूर्वाखयः not able to hear sundari mata kuhoshchu nakavate yani krishesh chandasi dadhati dadhati dadharshi bo bhutu teti te lasya panipanat sansanishyadat कनिक्रदत् अभरिभ्रत् दविद्वतो दविद्युतत् दरिभ्रत् दरित्रतः सरी श्रीपतं दरिवरिवृजन् वरिवृजन् मर्मृज्याग मर्मृज्यागनी गन्तीति च उदत् द्युति स्वाप्यो संप्रसादनं व्यथो लिति दीर्घ दीर्घम इनह किति अत आदेह तस्मानुद्दु तस्मानुद्विहदः अश्नोतेश्च भवतेदः ससुवेति निगमे निजां त्रयानां गुणश्रौ भ्रियामित अर्तिपिपत्ति अर्तिपिपत्योश्च बहुलं छन्दसि सन्यतः ओः पुयं ज्यपदे ओके धन्यवादः अग्रे पठामि किं विनोति द्रवति प्रवति प्लवति च्यवतीनां वा श्रूयते किम् श्रूयते यङ्लुकोः दीर्घो हितः नीघ्वञ्चु स्रंसु ध्वंसु भ्रंसु कसपतपदस्कन्दां नुगतो नुनासिकान्तस्य जप जभ दह दश भञ्ज पशां च चदफलोश्च उत्पदस्यातः तिच रीग्रिदुपदस्य च युग्रिकौ च लुकि ऋतश्च तन्वल्लघुनि चङ्पदेन लोपे दीर्घो लघोः अस्मृद्विपदप्रथभ्रदस्त्रि स्पशां विभाषा वेष्टि चेष्टयोः ईच गणः ंशांचो चतुर्व स्रवति सप्तदश इति चतुर्थः सप्तमाध्याय समाप्तः धन्यवादः धन्यवादः
गत इदानीम् अष्टमाध्यायः अद्य अष्टमाध्यायस्य अवलोकनं कुर्मः. गत अध्याये हलन्त शब्दः पुल्लिङ्गशब्दानाम् आरम्भः आसीत्. तत्र आदौ हकारः हकारान्तशब्दाः एवं वकारान्तरेफः मकारान्तशब्दाः दृष्टाः. अस्मिन् अध्याये नकारान्तशब्दाः शब्दानाम् अवलोकनं क्रियते. तत्र आदौ अन् नकारान्तशब्देषु अन्नन्तशब्दाः अन् इति अन्ते भवति तादृश अन्नन्तशब्दानाम् आदौ तत्र ते शब्दाः दीयन्ते. अनन्तसामान्यशब्दः अस्ति राजन् शब्दः. राजन् इति अनन्तसामान्यशब्दः. तत्र सुप्रत्यये किं भवति राजन् सु इति स्थिते तत्र सर्वनाम नान्तम् अङ्गमस्ति राजन् इत्यत्र. तत्र प्रातिपदिकस्य अन्ते नकारः अस्ति अङ्गं तु नकारान्तम् अङ्गमस्ति. नान्तस्य अङ्गस्य उपधादीर्घः भवति सर्वनामस्थाने च सम्बुद्धौ इति सूत्रेण नान्तस्य अङ्गस्य उपधादीर्घः भवति. तत्र राजान् सु इति भवति. हल्न्यादिना सुलोपः भवति पुनः नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपः भवति राजा इति भवति. आदौ उपधादीर्घः सुलोपः नलोपः नलोपे कृते राजा इति भवति. अन्य सर्वनामस्थानप्रत्ययेषु तत्र उपधादीर्घः भवति राजानौ राजानः राजानं राजानौ इति. सम्बुद्धौ तत्र सर्वनामस्थाने च असम्बुद्धौ इति उक्तत्वा तत्र सम्बुद्धौ उपधादीर्घः न भवति. तत्र अतः हे राजन् इत्येव उपधादीर्घः न भवति. एवं तत्र नलोपः अपि न भवति. सुप्रत्यये राजा राजान् इति स्थिते तत्र नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपं वयं कृतवन्तः. सम्बुद्धौ नलोपः न भवति न ङि सम्बुद्ध्योः इति सूत्रेण तत्र निषेधः क्रियते ङि प्रत्यये एवं च सम्बुद्धौ नलोपः न भवति इति. तेन अनेन तत्र सम्बुद्धौ नलोपः न भवति हे राजन् हे राजानो हे राजानः इति. भसंज्ञायां यत्र अजादिप्रत्ययेषु परेषु तत्र सूत्रम् अस्ति अल्लोपो नः इति. भसंज्ञकस्य अङ्गस्य अन् इति यः भागः अस्ति अनः अत् लोपः अनः अकारस्य लोपः भवति इति इति अस्ति. अतः तत्र राजन् अस्ति इत्यत्र अन् अनः अकारस्य लोपे कृते अल्लोपे कृते राज् न् अस्ति. तत्र ऋत्वविसर्गे कृत्वा श्चुत्वे कृते राज्ञः इति भवति राज्ञः. एवं सर्वत्रापि अजादिप्रत्ययेषु यत्र भसंज्ञकम् अङ्गं अङ्गस्य भसंज्ञा यत्र भवति तत्र अल्लोपोनः इत्यनेन अल्लोपे कृते एवं श्चुत्वे कृते राज्ञः राज्ञा राज्ञे राज्ञोः राज्ञाम् इत्यादि रूपाणि सिद्ध्यन्ति समानरीत्या रूपाणि सिद्ध्यन्ति. ङि प्रत्यये तत्र सप्तमी एकवचने सूत्रमस्ति विभाषा निश्योः इति. तत्र ङि प्रत्यये एवं च षि तत्र अल्लोपो नः विकल्पेन अल्लोपः विकल्पेन भवति इति. अतः अल्लोपे कृते राज्ञी इति भवति अल्लोप अभावे राजनी रूपद्वयं राज्ञी राजनी इति रूपद्वयं भवति. हलादिप्रत्ययेषु नलोपं कृत्वा नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपे कृते राजभ्यां राजभिः राजभ्यः राजसु इत्यादि नलोपः भवति नलोपः भवति. तदनन्तरं केवलं तत्र मेलनं भवति राजभ्यां राजभ्यः इत्यादि. तत्र
एकम एकः अंशः अधीतः नलोपः सुप्स्वर संज्ञातु विधिषु कृति इति. तत्र नलोपः तत्र चत्वारः अंशाः उक्ताः. चतुर्षु विधिषु एव नलोपः असिद्धः भवति, अन्यत्र न भवति. अतः अत्र अत्र किमर्थं नलोपे कृते राजाभ्याम् इति किमर्थं न भवति इत्युक्ते, तत्र मातोभिः स ऐस् सुपि च बहुवचने झल्येत् एतानि कार्याणि सुप्रत्ययान् आश्रित्य भवति. सुप् विधिः अस्ति, अतः सुप् विधिं प्रति नलोपः असिद्धः भवति. सुप् स्वर संज्ञा तु विधिषु कृति इति, सुप् विधिः स्वरविधिः संज्ञा एवं कृति तुग् विधिः एतान् विधीन् प्रति तत्र नलोपः असिद्धः भवति, अन्यत्र न भवति इति. अनेन तत्र अत्र नलोपः असिद्धः, अतः एतानि कार्याणि सुपि च वा अथवा बहुवचने झल्येत् एतानि कार्याणि न प्रवर्तन्ते. श्रूयते किल? श्रूयते. जस्ट् अ मोमेण्ट्, ऐ एम् सारी, जस्ट् अ मोमेण्ट्. क्षम्यताम्. अनन्त शब्देषु एव अग्रिमः प्रभेदः अस्ति. तत्र सूत्रम् अस्ति न संयोगात् वमन्तात् इति. यत्र वकार मकारान्त संयोगः अस्ति ततः परतः अस्ति चेत् तत्र अल्लोपः न भवति. उदाहरणं दत्तमस्ति आत्मन् शब्दः, तत्र तकार मकारसंयोगः अस्ति, तस्मात् परतः अन् अस्ति, अन् इति भागः अस्ति. अतः मकारः संयोगस्य अन्ते अस्ति इत्यतः तत्र अल्लोपः न भवति. एवं यज्वन् शब्दः, तत्र संयोगान्ते वकारः अस्ति, अतः तत्रापि अल्लोपः, यत्र भसम्यक अङ्गस्य अल्लोपः न भवति. एवं ब्रह्मन् अध्वन् इत्यादि अपि उदाहरणानि सन्ति. तत्र सर्वत्रापि भसंज्ञकस्य अङ्गस्य अल्लोपः न भवति. अतः आत्मनः, आत्मना, आत्मने, आत्मनाम् इत्यादि रूपाणि भवन्ति. अन्यत्र सर्वत्रापि राजन् शब्दवत् समानरीत्या रूपाणि भवन्ति. आत्मा यथा राजा राजानो राजानः इति अस्ति, तादृशं रूपाणि भवन्ति. पदसंज्ञायां नलोपः आत्मभ्याम् आत्मभिः इत्यादि भवन्ति. अनन्त शब्दाः दृष्टाः. अग्रिमम् अस्ति इन् अन्त सामान्यशब्दः.
इन इति अन्ते भवति. तत्र गुणिन इति शब्दः दत्तः अस्ति. तत्र सूत्रमस्ति इन्हन् पूषार्यम्नां शौ इति सूत्रमस्ति. तत्र वस्तुतः किम् उच्यते, इन्नन्तशब्दानाम् एवम् इन्हन् हन् इति शब्दस्य भूषन् अर्यमन् एतेषां शब्दानां शौ नाम शि शि परे एव तत्र उपधादीर्घः भवति इति उच्यते. शि नाम जस् शसोः शिः इति तत्र नपुंसकलिङ्गे जस् जस् शस् प्रत्ययोः परे एव तत्र उपधादीर्घः भवति इति. परन्तु अन्यदेकं सूत्रं दत्तमस्ति सौ च इति. एतेषां तत्र इन्हन् पूषार्यणां शौ इति अनुवर्तते. एतेषां शब्दानां सौपरे अपि उपधादीर्घः भवति. सौ केवलं सौ परे एव सौपरे सुप्रत्यये परे उपधादीर्घः भवति इति सौ च इति सूत्रेण इति उक्तत्वा तत्र गुणिन् सु इति कृते तत्र उपधादीर्घः भवति गुणीन् इति. पुनः नलोपे कृते गुणी इति भवति. अन्यत्र सर्वनामस्थाने तत्र उपधादीर्घः न भवति. सुप्रत्यये एव इन्नन्तानां शब्दानाम् एवं च इन् हन् हन् अन्तः शब्दः एवं पूषन् अर्यमन् एतेषां शब्दानामपि सुप्रत्यये एव उपधादीर्घः भवति. सर्वनाम अन्य सर्वनामस्थाने प्रत्यये परे उपधादीर्घः न भवति. गुणिनौ गुणिनः गुणिनं गुणिनौ इत्यादि भवति. सम्बोधने हे राजन् तादृशमेव अत्र हे गुणिन् इति भवति. गुणिनः अत्र भसम्यकस्य अङ्गस्य यतोहि अन् नास्ति. अत्र इन् एव इन्नन्तः शब्दः एव अन् एव नास्ति. अतः अल्लोपोनः इत्यस्य प्रसक्तिः एव नास्ति. गुणिनः गुणिना इति सामान्यवर्णमेलनमेव. पदसंज्ञायां न लोपः भवति. गुणिभ्यां गुणिभ्यः गुणिषु इत्यादि भवति. अत्र सुप्रत्यये विशेषः अस्ति सौच इत्यनेन. तत्र एव सुप्रत्यये एव उपधादीर्घः भवति. अन्य सर्वनामस्थानप्रत्ययेषु उपधादीर्घः न भवति. समानरीत्या शार्ङ्गिन् यशस्विन् अन्य इन्नन्तानां शब्दानामपि समानरीत्या रूपाणि भवन्ति. तस्मिन् एव क्रमे तत्र सूत्रमस्ति किल इन्हन् पूषार्यम्नांशौ. तस्मिन् एव क्रमे अग्रिमः शब्दः अस्ति हन् अन्तः शब्दः. वृत्रहन् इति शब्दः अस्ति. वृत्रहन् इति इन्द्रः. वृत्रहन् इत्यस्य अर्थः तु इन्द्रः इति उच्यते. अत्र सुप्रत्यये समानरीत्या सौच इत्यनेन तत्र उपधादीर्घः भवति. नलोपे कृते वृत्रः इति भवति. अन्य सर्वनामस्थाने स्थानेषु वृत्रहन् औ इति स्थिते तत्र वस्तुतः णत्वं भवति वा इति प्रश्नः अस्ति. सामान्यतः णत्वं तु रषाभ्यां नोणसमानपदे इति समानपदे तत्र णत्वं भवति अथवा वाङ्मयवायेपि इति तादृशं भवति. अयं शब्दः समस्तपदमस्ति. वृत्रहन् इति समस्तपदमस्ति. पूर्वपदमस्ति उत्तरपदमस्ति. अत्र विशिष्टं णत्वविधायकम् एकं सूत्रं दत्तमस्ति. एकाजुत्तरपदे णः इति णत्व रषाभ्यां नौणः समानपदे इत्यनेन णत्वं न भवति. अन्येन सूत्रेण एतत् एकाजुत्तरपदे णः इति सूत्रेण णत्वं विधीयते. तत्र किम् उच्यते इत्युक्ते पूर्वपदम् अस्ति उत्तरपदम् अस्ति. उत्तरपदम् एकाच् भवेत् एवं तत्र पूर्वपदे निमित्तं रेपः भवति.
उत्तरपदे नकारः भवति सः नकारः कीदृशं भवेत् इति नियमत्रयम् उच्यते नकारः प्रातिपदिकान्ते भवेत् अथवा नुमागमस्य नकारः भवेत् अथवा प्रत्ययस्य नकारः भवेत् एतेषु त्रिषु एकः भवति चेत् तत्र णत्वं भवति इति उच्यते अत्र वृत्र हन् औ इत्यत्र हन् इति यद् उत्तरपदमस्ति तत् एकाचस्त्यत्र अकारः हन् इत्यत्र अकारः अस्ति अतः एकाजस्ति एवं सः नकारः हन् इति एव प्रातिपदिकं वृत्र हन् इत्येव प्रातिपदिकं नकारः प्रातिपदिकस्य अन्ते अस्ति अतः सो दट् कण्डिशन् इस् साटिस्फैड् अतः एकाज उत्तरपदेणः इति सूत्रेण णत्वं भवति वृत्रहणौ वृत्रहणः वृत्रहणं वृत्रहणौ इति भसंज्ञायां किं भवति एकं सूत्रमस्ति होहन्तेर्निन्नेषु इति तत्र हनु धातोः हकारस्य ङिति ङित् प्रत्यये परे अथवा ङित् प्रत्यये परे नकारे परे वा तत्र हन् धातोः हकारस्य कुत्वं भवति इति हकारस्य कुत्वं नाम तत्र आन्तरतम्यात् खकारः भवति अत्र वृत्रहन् शस् इत्यत्र भसंज्ञा अस्ति अन्नन्तमस्ति भसंज्ञा अस्ति अलोपे कृते वृत्रः न अस्ति भवति तत्र अलोप अनन्तरं तत्र हन् भागः अस्ति तस्य हकारस्य परतः नकारः अस्ति सो नकारे परे इति सः तद्निमित्तमपि तत्र अस्ति अतः नकारे परे हन् धातोः हकारस्य कुत्वम् अर्थात् खकारः भवति वृत्र तत्र वृत्रघ् हकारस्य स्थाने हकारः भवति वृत्रघ्नः इति भवति समानरीत्या यत्र यत्र भसंज्ञा अस्ति तत्र कुत्वे कृते वृत्रघ्ना वृत्रघ्ने वृत्रघ्नः वृत्रघ्नाम् इत्यादि भवन्ति ङि प्रत्यये तत्र सप्तमी एकवचने विभाषा निश्योः इत्यनेन अलोपस्य विकल्पः रूपद्वयं वृत्रघ्नि वृत्रहणि इति भवति पदसंज्ञान् अलोपः वृत्रहभ्यां वृत्रहभिः वृत्रहसु इति अत्र विशेषद्वयमस्ति णत्वविधानं सूत्रम् एकाज उत्तरपदेणः इति एवं भसंज्ञायाम् अलोपे कृते तत्र हकारस्य कुत्वं भवति यतोहि इट् इस् फालोड् बै द नकार आफ्टर् द अल्लोप द हकार इस् फालोड् बै नकार सो नकारे परे इति तत् निमित्तं तत्र पूरि तत्र प्राप्यते अतः तत्र हकारस्य कुत्वं भवति वृत्रघ्नः वृत्रघ्नाम् इत्यादि तत्र इन् हन्त् पूषार्यम्नाम् इति दृष्टं पूषन् शब्दः तत्रापि सौच सुप्रत्यये सौच इत्यनेन उपधादीर्घः पूषा इति अन्यत्र सर्वनामस्थाने उपधादीर्घः नास्ति पूषणौ पूषणः इत्यादेव भसंज्ञायाम् अल्लोपः भवति पूष्णः पूष्णा पूष्णे इति सप्तम् एकवचने रूपद्वयं पूष्णि पूषणि पदसंज्ञायां न लोपः पूषभ्यां पूषसु इत्यादि भवति अग्रिम शब्दः अस्ति मघवन् शब्दः तत्र मघवन् शब्दस्य मघवा बहुलम् इत्यनेन विकल्पेन तृ आदेशः इति
उच्यते तृ आदेशः भवति इति. अतः तत्र सर्वत्रापि तृ आदेशः तृ आदेशयुक्तम् एकं रूपं सर्वत्रापि विभक्तिप्रत्ययेषु सर्वत्र तृ आदेशः भवति. एकं तु तृ आदेश अभावे अन्यानि रूपाणि भवन्ति. तृ आदेशपक्षे किं भवति इत्युक्ते तत्र मघवन् इति अस्ति मघवन् स् इति तत्र तृ आदेशे कृते तृ इति तत्र तकारः एव तकारः आदेशः ऋकारः इत्सम्यकः मघवत् स् इति भवति. ऋकारः इत् इत्यनेन तत्र उगित् इति भवति. ऊ इति एते त्रयः यत्र इत्सम्यकाः सन्ति तत्र उगिदचां सर्वनामस्थाने अधातोः इति सूत्रेण सर्वनामस्थाने परे नुमागमः भवति. मघवत् इति अस्ति तत्र नुमागमे कृते मघवन्त् इति भवति. सुलोपे कृते तदनन्तरं संयोगान्तस्य लोपः इति लोपे कृते तत्र तकारस्य अपि लोपः भवति मघवन् इति भवति. तदनन्तरं वयं सर्वनामस्थाने च सम्बुधौ इत्यनेन उपधादीर्घं कुर्मः मघवान् इति भवति. तत्र वयं संयोगान्तस्य लोपः इति लोपं कृत्वा लोपं कुर्मः तत्तु त्रिपाद्याम् अस्ति. तदनन्तरम् सर्वनामस्थाने च सम्बुद्धौ इति उपधादीर्घं कुर्मः. कथं तत्र असिद्धं भवेत् इति चेत् तत्र मघवा बहुलम् इति बहुलग्रहणसामर्थ्यात् तत्र असिद्धत्वं बाधित्वा उपधादीर्घं वयं कुर्मः मघवान् इति. अन्य सर्वनामस्थानप्रत्ययपरेषु अत्र आदेशं कृत्वा मघवत् इति भवति. तदनन्तरं नुमागमे कृते मघवन्त् इति भवति. पुनः नश्चापदान्तस्य झलि इति तत्र अनुस्वारं कृत्वा पुनः परसवर्णं कुर्मः मघवन्तौ मघवन्तः मघवन्तं मघवन्तौ इति. तत्र तदनन्तरं मघवत् तृ आदेशे कृते भसंज्ञायां कोऽपि विशेषः नास्ति मघवतः मघवता इति केवलं वर्णमेलनमेव. पदसंज्ञायामपि तकार तृ आदेशे कृते पुनः जष्त्वे कृते मघवद् मघवद्भ्यां मघवद्भिः इत्यादि केवलं जष्त्वमेव. अतः अत्र सर्वनामस्थाने एव विशेषः तत्र तृ आदेशं कृत्वा तदनन्तरं तत्र उगित् इति कारणेन तत्र नुमागमः विधीयते. तृ आदेश अभावे यतोहि सः विकल्पेन अस्ति तृ आदेशः तु विकल्पेन अस्ति. तृ आदेश अभावे तत्र मघवन् इति राजन् शब्दवत् रूपाणि भवन्ति मघवा इति मघवानौ मघवानः मघवानं मघवानौ इति. भसंज्ञायां सूत्रमस्ति श्वयुव मघोनाम् अतद्धिते. तत्र मघवन् शब्दस्य अन्नन्त नाम तत्र तृ आदेश अभावे इति सूचनार्थम् अन्नन्त मघवन् शब्दस्य भसंज्ञकस्य अङ्गस्य तत्र सम्प्रसारणं भवति इति. सम्प्रसारणं वकारस्य सम्प्रसारणम् उकारः भवति. सो मघवन् अस् इत्यत्र सम्प्रसारणे कृते मघ उ अन् इति पूर्वरूपं कृत्वा पुनः गुणे कृते मघोनः इति भवति. समानरीत्या मघोना मघोने भसंज्ञायां तत्र सम्प्रसारणं क्रियते मघोना मघोने इति. पदसंज्ञायां न लोपः मघवभ्यां मघवसु. पदसंज्ञायां राजन् शब्दवदेव भवति. भसंज्ञायां तु तत्र सम्प्रसारणं क्रियते. अतः वकारस्य सम्प्रसारणम् उकारः सम्प्रसारणे कृते पुनः गुणे कृते मघोनः मघोन मघोनाम् इत्यादि रूपाणि भवन्ति. अतः सर्वत्रापि सर्वेषु प्रत्ययेषु रूपद्वयं भवति.
यथा सामान्यतः वदामः चेत् भवान् शब्दः, भवान् शब्दवत् एकं भवान् भवन्तो भवन्तः भवन्तम् इत्यादि भवान् शब्दवत् अथवा मतु प्रत्यय शब्दवत् बुद्धिमान् बुद्धिमन्तो भवान् शब्दवत् सम्पूर्णतः एकं रूपम्, अपरं रूपं तु राजन् शब्दवत् राजा राजानो राजानः इति राजन् शब्दवत् अपरं रूपं सम्पूर्ण रूपाणि राजन् शब्दवत् अपरं रूपं भवति. आहत्य अपि आहत्य रूपद्वयं भवति सर्वेषु प्रत्ययेषु. समान सूत्रेण श्व युव मघोनाम् अतधिते इति तत्र श्व शब्दः अस्ति, तस्य शब्दस्य अपि भसंयकाङ्गस्य सम्प्रसारणं भवति. श्व तत्र सर्वनामस्थाने समा राजन् शब्द श्व राजा राजं राजः तथा श्वा श्वानो श्वानः इत्यादि भसंज्ञायां तत्र सम्प्रसारणं भवति वकारस्य उकारः सम्प्रसारणे कृते शुनः इत्यादि शुनः शुना शुने शुनाम् इत्यादि भवति पदसंज्ञायां न लोपः. अत्र श्वन् शब्दस्य भसंज्ञायां सम्प्रसारणं तदेव सः एव विशेषः. युवन् समानसूत्रे दत्तं दीयते श्व युव मघोनाम् अतदिते इति, अत्रापि युवन् शब्दस्यापि भसंज्ञायां सम्प्रसारणं भवति. अत्र यकारः वकारः इति वर्णद्वयमस्ति, तत्र कस्य वर्णस्य सम्प्रसारणं करणीयम् इति भ्रमः भवति. तत्र एकं सूत्रमस्ति न सम्प्रसारणे सम्प्रसारणम् इति. सो सम्प्रसारणे परे तत्र पूर्वस्य सम्प्रसारणं न भवति इति, अतः द्वितीयवर्णस्य एव सम्प्रसारणं भवति. वकारस्य युवन् इत्यत्र वकारस्य एव सम्प्रसारणं भवति. सम्प्रसारणे कृते तत्र यूनः इति भवति, यूनः यूना यूने यूनाम् इत्यादि पदसंज्ञायां कोऽपि विशेषः नास्ति. अर्वन् इति शब्दः अस्ति, तत्र सूत्रमस्ति अर्वणस्त्रसावनन्यः इति. तत्र अर्वन् शब्दस्य असौ नाम सुप्रत्ययं विहाय अन्यत्र अनन्यः नञ्रहितस्य अर्वन् शब्दस्य सुप्रत्ययं विहाय अन्य प्रत्ययेषु परेषु अर्वन् शब्दस्य तृ आदेशः भवति इति. अतः सुप्रत्यये तृ आदेशः न भवति, उपदादीर्घेन लोपे कृते अर्वा इति भवति. अन्यत्र सर्वत्रापि तृ आदेशः क्रियते. सर्वनामस्थाने तृ आदेशं कृत्वा तत्र उगिदचां सर्वनामस्थाने अधातोः इत्यनेन नुमागमः भवति. अर्व पुनः अनुस्वारे परसवर्णे कृते अर्वन्तौ अर्वन्तः अर्वन्तम् अर्वन्तौ इति. अन्यत्र भसंज्ञायां केवलं वर्णमेलनम् अर्वतः अर्वता अर्वताम् इत्यादि. पदसंज्ञायां जष्त्वं क्रियते तावदेव, अर्वद्भ्यां त्वम् अर्वत्सु इत्येव. अस्तु, यावत् पर्यन्तं भगिन्या पाठितं तावत् पर्यन्तस्य पुनरावर्तनं कृतम्. इदानीम् अभ्यासान् पश्यामः. वक्तुमिच्छन्ति अस्तु
ज्योति भगिनी नमस्ते भगिनी अर्वन जस नकारांधः पुल्लिङ्गः अर्वन शब्दस्य प्रथमा बहुवचन विवक्षायां अत्र सर्वनामस्थाने अर्वणस्त्रसावनञः इति सूत्रेण त्रि आदेशः भवति अतः अर्वन अस इति अर्व त अस इति भवति अनन्तरं उगितजां सर्वनामस्थाने अधादोः इति नुमागमं कृत्वा अर्वन्त अस इति भवति अनन्तरं अर्वन्तस् ऋत्वे विसर्गे अर्वन्तः इति रूपम् रूपं तु समानमेव परन्तु तत्र नष्टापदान्तस्य झलि इति अस्तु अस्तु अनुस्वारः भवति अनुस्वारः भवति अनन्तरं अनुस्वरस्य परसवर्णः भवति धन्यवादः धन्यवादः मैथिली भगिनी मैथिली यस मगवन ये चतुर्थी भक्ति एक एकवचन वक्षायां मगवा बहुलम इति तृतीय पक्षे मगवत ये मगवते द्वितीयम रूपम बस संज्ञायां श्व युव मगोनाम इति संप्रसारणं भवति तदा मग उ अन ये संप्रसारणं च इति पूर्वरूपं भवति मग उन ए आद्गुणः इति मगोन ए मगोने मगोने रूपद्वयं किं प्रथमं भावनं मगवा बहुलं तृतीयपदं मगवते द्वितीयरूपं द्वितीयरूपं बसंज्ञायां शैव मगोनाम् इति संप्रसारणम् दट्स् फैन् Just asking the rupa, Kim. Magavate, magavate, magone. Magavate, magone. Tatra sutram sampurnataha vadama cha samyak bhavati. Shva yuva magonam atadhite. Tatra tadapi asti. It will be better if you say the full complete sutra. Shva yuva magonam magona, atadhite. Atadhite. And samprasaranacha. Tatra purva rupam vidhayakam sutram asti. धन्यवाद भगिनी संप्रसारणाच्च इति पूर्वरूपम् उमा भगिनी नमस्ते भगिनी वृत्रहन् हौ प्रथमा विभक्ति द्विवचन विवक्षायां औ प्रत्यये परे वृत्र एका अत्र वर्णमेलनम् एव भवति वृत्र हनौ एकाच् उत्तरपदे नः इति उक्त इत्यनेन नकारस्य नकारणत्वं भवति वृत्र हनौ इति रूपम् वृत्र हनौ एकाच् उत्तरपदे नः इत्यनेन नत्वं भवति वृत्रहणौ श्यामला भगिनी नमस्ते शार्ङ्गिन् सु सौजसमौ चष्टाभ्याम्बिस् एभ्याम्ब्यस् नसिभ्याम्ब्यस् मसोसां न्योत्सुप इति प्रथम एकवचन विवक्षायां सुप्रत्यये शांगीन इस सौच इति उपदादीर्घे हल्म्याभ्यो दीर्घा सुतिस्य प्रक्तम हल इति सुलोपे शांगीन नलोप प्रातिपदिकान्तस्य इति नलोपे शांगी इति रूप समीचीनं सौच इत्यनेन उपदादीर्घः भवति अनन्तरं सुलोपः नलोपः शांगी अदेव वदामि वा अस्तु वद युवन आम सौजसमौ इति षष्टि बहुवचन विवक्षायां
श्व युव मगोनाम अतद्दिते इति संप्रसारणे यु उ अन आम संप्रसारणाच्च इति पूर्वरूपे यु उन आम अकसवर्णे दीर्घः इति सवर्णदीर्घे यूनाम इति रूपम् यूनाम संप्रसारणं भवति पूर्वरूपं अनन्तरं दीर्घः यूनाम धन्यवादः दीपा भगिनी दीपा रंगराजन भगिनी राम राम नमस्ते राम राम राजन स्वौच समौ इति सूत्रे सप्तमी एकवचन विवक्षायां ई प्रत्यये विभाषा विश्योः इति अलोप पक्षे राजन राज न ई इति भवति तदा स्तोश्चुनाश्चुः इत्यनेन राज्ञी इति भवति तदेकं रूपम् अलोप अभावे राजनी इति भवति विभाषानिश्योः इत्यनेन अलोपस्य विकल्पः अलोपपक्षे राज्ञी अथवा राजनी अस्तु धन्यवादः अग्रिमं वदति वा आम् आत्मन आ इति भवति आत्मन्ता तृतीय एकवचन विवक्षायां स्वौच समौ इति सूत्रेण तत्र न संयोगात् संयोगात् वमन्तात् इति अल्लोप निषेधः भवति अतः आत्मना इति भवति तावदेव तत्र रूपं सरलमेव परन्तु तत्र न अल्लोपः न भवति सामान्यतः राज्ञा राजन् शब्दे तत्र अल्लोपः क्रियते अत्र अल्लोपः न भवति किमर्थं न संयोगात् वमन्तात् अत्र संयोगः अस्ति अन्ते मकारः अस्ति मकारान्तसंयोगः अस्ति अतः अत्र अल्लोपः निषिध्यते आत्मना इत्येव मैथिली रामस्वामी भगिनी हन नस ब्रह्महन अस अल्लोपो नः इत्यनेन अकार लोप भवति ब्रह्म ह अन अस अनन्तरं हो हन्ते न्येन नेषु इत्यनेन हकारस्य घकार आदेशः भवति ब्रह्मघ न अस पृथ्वे विसर्गे ब्रह्मघ अल्लोपे कृते होहन्ते निन्येषु इत्यनेन हकारस्य कुत्वं सो घकारः कुत्वे कृते ब्रह्मघ्नः अग्रिमं वदति वा मघवन् जस् मघवन् अस् अत्र त्रु आदेश रूपद्वयं भवति त्रु आदेशे मघवत् अस् भवति अनन्तरं उगितचाम सर्वनामस्थाने अधातोः इत्यनेन नुमागमः मघवन्त् अस् अनन्तरं मघवन्तस् मघवन्तः तत्र नश्च पदान्तस्य जदि इत्यनेन नकारस्य अनुस्वारादेशः भवति मघवन्तः अनुस्वारस्य ययि परसवर्ण इत्यनेन मघवन्तः नकाररूपे मघवन् अस् आदेश अभावे तृ आदेश अभावे मघवन् अस् सर्वनामस्थाने च सम्बुद्धौ इत्यनेन उपदादीर्घः मघवान् अस् रूपे विसर्गे मघवानः मघवन्तः तृ आदेशपक्षे मघवन्तः तृ आदेश अभावे मघवानः यथा भवान् शब्दवत् भवान् भवन्तो भवन्तः सो भवन्तः तद्वत् मघवन्तः इति अपरं राजन् शब्दवत् राजानः मघवानः
धन्यवाद धन्यवाद पोषण श्यामला भगिनी पूषण श्रूयते वा हाँ श्रूयते भगिनी पूषण अम सौजसमौ इति द्वितीय एकवचन विवक्षायां अट्कुम अट्कुप मांगनुम यया एपि इति नत्वम सौच इति नियमात उपदा दीर्घः न पूषणम् इति रूपं सामान्यतः अम इति सर्वनामस्थानम् अस्ति तत्र सर्वनामस्थाने च संबोधः भवति उपदा दीर्घः सामान्यतः भवति परन्तु नियमात तत्र सौच इति नियमात इन हन पूषण आर्यमन एतेषां शब्दानां सुप्रत्यये एव उपधादीर्घः भवति अन्य सर्वनामस्थानेषु परेषु उपधादीर्घः न भवति पूषणम् इत्येव अस्तु अभ्यासः समाप्तः एकं लघु एतत् अनौन्समेंट अस्ति भगिनी सौम्या भगिनी उक्तवती द अपलोड्स विल बी the videos new lessons will be uploaded from Jan 6th that's Friday January 6th dinanke nutana paathanam uploading bhavishyati iti she will also be sending an email about that kebhi prashnaha santi va So, so after a small break, we'll be continuing with the rest of the lesson. The 8th chapter continuation will be there from January 1st week. And it was a great opportunity for me to revise all the first 2-8 chapters, whatever the Subanta Prakaranam till now. It's a great opportunity for me to revise and also I was able to explain it. Dhanyavadaha. Dhanyavadaha, Bhagini. Dhanyavadaha. Milamaha. Agri, January Prathama Saptaha Anantaram Milamaha. Asmakum api abhyasaha bhavat. Dhanyavadaha. Milamaha. Dhanyavadaha. Dhanyavadaha. हैंड रेस अस्तु धन्यवादः मिलामः